तं स्वाहा तं स्वदा तं एव षट्कार सरात्मिका सुदातयमक्षर नित्ये त्रिदा मात्रात्मिका स्थिता अथ मात्रा स्थिता नित्या या अनुच्चार्या विशेषत तयमेव सन्ध्या सावित्री तयं देवी जननी परा तये तद्धार्यते विश्वं तये तस्य जगे जगत् तये तत्पाल्यते देवी तमत्सन्ते च सर्वदा विशिष्ट सृष्टिरूपतं स्थितिरूपा च पालने तथा समृद्धिरूपान्ते जगतस्य जगन्मये महाविद्या महामाया महामेधा महाश्रुतिया महामोहा च भवति महादेवी महेश्वरी प्रकृतिस्तं च सर्वस्य गुणात्रय विभाविनी कालरात्रिर्महारात्रिर् महारात्रिश्च दारुणा तं स्तेस्तमीश्वरितं हरिस्तं बुद्धिर्बदलक्षणा लज्जा पुष्टिस्तदा तुष्टिस्तं शान्ति शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाण भूषण्डी परिग आयुधा सम्म सम्म तरावशेष सम्म वेश तति सुन्दरी परा पराणां परमा तमेव परमेश्वरी।